सर्वदेवकृतलक्ष्मीस्तोत्रम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परो शुद्धसत्त्वस्वरूपे च कोपादि परिवर्जित्ये उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राशेश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मी देवो देवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रास्येश्वरी त्वं च वृन्दावने वने कृष्णप्रिया त्वं भण्डिरे चन्द्राचन्दनकानने विरजाचम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे इत्युक्त्वा देवताः सर्वे मुनयो मनवस्थमम् रुरुदु नम्रवदनाः शुष्ककण्ठस्थतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातः उत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यं विनीतां च सुतां सतीं सुशीलां सुन्दरीं रम्या मतिसुप्रियवादिनीं पुत्रपौत्रावतीं शुद्धां कुलजाकोमलाम्बरम् अपुत्रो लभते पुत्रं वैष्णवचिरजीवनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्ये लभते राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभत बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभत कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्मक्ष सुहृदत्पदम्।